अभिवादये अहमस्मि सुनील जोशी अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणे अस्मिन् अथ वार्ताः भारतेन दृढ़तया प्रतिपादितं यत् अन्ताराष्ट्रिय निःशस्त्रीकरण कार्यक्रमं बाधितुं पाकिस्तानं एकाकी नैव दायित्वं भजते संयुक्त राष्ट्र संघे पाकिस्तानेन विहितां टिप्पणीं उत्तरयता भारतेन निगदितं यत् पाकिस्तानेन आतंकवादाय प्रदीयमानं सक्रियं समर्थनं शान्तिस्थैर्ययोः कृते महत्तमं तर्जनमस्ति भारतेन समुदीरितं यत् पाकिस्ताने सततं संवर्धमानं पारमाणविक मायुधं आतंकवादी संघटनैः सह प्रशासनस्य सुदृढ सम्बन्धः च जगति महत्तर्जनं जनयति प्रतिरक्षा मन्त्रिणा श्रीमनोहर पर्रिकरेण निगदितं यत् पारेसीमं विशिष्टसैन्याक्रमणार्थम् अस्माकं सैन्यबलानि अथ च प्रधानमन्त्री श्रीनरेन्द्रमोदी श्रेयः अर्हन्ति तेनोक्तं यत् ये खलु अमुं विशिष्टं सैन्याक्रमणं विरुन्धन्ति तेऽपि श्रेयोभाजो भवितुम् अर्हन्ति श्रीपर्रिकरः अवादीत् यत् वयं शान्तिकामाः स्मः परञ्च अस्माकं शान्तिकामना कातर्यं नावगम्येत केरलराज्ये रमिथनाम्नः एकस्य भाजपादलीयकार्यकर्तुः हत्या कृता कन्नूरनगरे एकेन जनसम्मर्देन आक्रान्तः सः चिकित्सालयगमनक्रमे प्राणान् अत्यजत् भाजपादलेन एषा घटना विगर्हिता दलेन अद्य राज्यव्यापी कर्मविरामः घोषितः संयुक्तराष्ट्रसङ्घस्य मानवाधिकारायोगप्रमुखः तर्जितवान् यत् डोनाल्ड ट्रम्पस्य वक्तव्यानि सङ्केतयन्ति यत् अमेरिकादेशे राष्ट्रपतीयनिर्वाचने विजयी सन् असौ भयङ्करः सेत्स्यति जिनेवानगरे एकस्मिन् वार्ताहरसम्मेलने असौ अवोचत् यद् अधुनावधि ट्रम्पेन यत्किमपि भणितं तद् परिवर्तितं तिष्ठति चेत् विजयी ट्रम्पः अन्ताराष्ट्रियरूपेण भयावह भविता सम्प्रति द्रुतवार्ताः जम्मूकश्मीरस्य पम्पूरनगरे दिनत्रयात् प्रवर्तिते सङ्घर्षे सर्वेऽपि त्रयः आतङ्कवादिनः व्यापादिताः अनेन साकमेव 56 होराभ्यः प्रवर्तितम् अभियानं समवसितम् पाकिस्ताने वार्ताहरान् विरुद्ध्य अनुष्ठीयमानं कार्यजातम् आलक्ष्य अमेरिकादेशेन चिन्ता प्रकाशिता तत्र डॉन वार्तापत्रस्य वार्ताहरस्य विदेशयात्रासु प्रतिबन्धानन्तरम् एषा प्रतिक्रिया अभिव्यञ्जिता ब्रिक्स देशानां माध्यम व्यापार मेलकं गतदिने नवदिल्ल्यां प्रगति मैदान परिसरे प्रारब्धम् एयर इंडिया विमान समवायेन दिल्लीतः सैन फ्रांसिस्को नगरं प्रयातुम् अभिनवो मार्गः घोषितः विमानानि प्रशांत महासागरोपरि उड्डीय सैन फ्रांसिस्को नगरं प्राप्स्यन्ति ततश्च अटलांटिक सागरोपरि उड्डीय प्रतिनिवर्तिष्यन्ते विश्व बलोच महिला व्यूहस्य अध्यक्षा नायला कादरी महोदया अवादीत् यत् पाकिस्तानं शान्तिमय प्रदर्शनानि तृणाय न गणयति तत्तु सर्जिकल स्ट्राइक कोटिकस्य विशिष्टाक्रमणस्यैव भाषाम् अवगच्छति अमेरिका राष्ट्रपति बराक ओबामा महोदयः अवादीत् यत् रिपब्लिकन पार्टी दलस्य नेतृभिः डोनाल्ड ट्रम्प इत्यस्मै प्रदत्तं समर्थनम् औपचारिकरीत्या परावर्तनीयं डोनाल्ड ट्रम्पः महिलानां विषये स्वीय विवादास्पद टिप्पणी कारणात् डेमोक्रेट पार्टी दलस्य आलोचना भाग संवृत्तः फ्रांस देशे इस्लामिक स्टेट इत्यातंकवादी गुल्मस्य यः एकमात्रम् अवशिष्टः आतंकी सलाह अब्दे सलामः अस्ति तस्य अधिवक्तृभिः तस्य वादप्रस्तुतये निराकृतम् सीरिया देशे एलेप्पो नगरे रशिया देशस्य वायव्याक्रमणैः न्यूनातिन्यूनं 25 कालकवलीभूताः पुर्तगाल देशस्य प्राक्तनः प्रधानमन्त्री अन्तोनियो गुतरसः अद्य औपचारिकरीत्या संयुक्तराष्ट्रसङ्घस्य महासचिवपदे नियोजयिष्यते असौ संयुक्तराष्ट्रसङ्घस्य नवमो महासचिवो भविता हैती देशे मैथ्यू झंझावातेन मृतानां संख्या सहस्राधिका संवृत्ता इदानीं तत्र विसूचिका महाज्वरस्य तर्जनं वर्धते तराम् वार्ता संस्करणम् एतत् सम्पद्यते अधुना अभिनववार्ताभिः सह पुनः उपस्थास्यामः भूयात् तावत् मङ्गलम्